जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं
धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमशङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्।
ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्
ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जवाकुसुमो शङ्काशङ्कस्य पेयं महादूतिं धान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्